స్టార్ట్. అందరికీ నమస్కారం. అందరికీ నమస్కారం. నా పేరు శరధృతి. మా అమ్మగారి పేరు లక్ష్మీ ప్రసన్న. మా నాన్నగారి పేరు మనోహర్. మా గురువు గారి పేరు సుధావాణి గారు. ఇప్పుడు నేను 10వ అధ్యాయం చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ దశమోऽధ్యాయः విభూతియోగः. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేऽహం ప్రీయమానాయ వక్ష్యామి హితకామ్యया न मे विदुस्तुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेति लोकमहेश्वरम् असम्मूढस्य मत्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः शमः सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गता प्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि देवर्षिनारदस्तथा దేవర్షిర్నార आस्तितो देव आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा आ- असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेवा जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि कथमे कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वातो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः प्राधान्यन्तः कुरु श्रेष्ठ नास्त्यन्तो विस्तरयिष्यमे अहमात्मा गुडाकेश सर्वभूताश्रयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं वा- आ- आदित्यानामहं विष्णुः ज्योतिष्यां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मीरुशिखरिणामहं पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपाम् आयुधानामहं वज्रं
धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पावनः पवतामस्मि पवनः पावनः पवतामस्मि रा- पवनः पवतामस्मि रामशस्त्रभृतामहं जषाणां जषाणां मकरश्चास्मि श्रोत्रासामस्मि जाह्नवी सर्गनामादिरन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्या वादः प्रवदतामहम् अक्षरानामकारोऽस्मि द्वन्द्वः समसि कस्य च अहमेवाक्षयः कालः दाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक् च नारीणां श्रुतिमेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुसना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्छापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं मया भूतं चराचरम् नातोऽस्ति मम दिव्यानां विभूतीनां विभूतीनां च परन्तप नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपा येष तु देशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश अथवा बहुनैतेन किं ज्ञातेन तवार्जुन दृष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ఉమ్, బాగా చెప్పావు శరదృతి. కాకపోతే చిన్న చిన్న మిస్టేక్స్ రెండు మూడు వచ్చినాయి. 15th లో దేవదేవ జగత్పతే, అది దేవదేవా జగత్పతే అన్నాం, అదొక చిన్న కరెక్షన్. 16th లో కేషు కేషు చ భావేషు, అది కేశను ఏదో వేరే ఏదో అన్నావు, కేశ కేశ చ భావేషు అని, అదొకటి చిన్నది. విస్తరస్యమే, ఇది నేను క్లాస్లో కూడా నీకు చెప్తున్నా చాలాసార్లు, విస్తరస్యమే అని వస్తుంది. అది ఏది 19th లో నాస్త్యంతో విస్తరస్యమే, నేను నీకు చాలాసార్లు కరెక్షన్స్ చెప్పాను అది, అయినా మళ్ళీ ఇక్కడ కూడా మళ్ళీ రిపీట్ అయింది అంతే. 33లో సామాసిక సామాసికస్య, అక్కడ ఏదో చిన్న కొంచెం ఇటు అటు అయింది, మిగిలిన ఒకటి రెండు చోట్ల ఓన్గానే చెప్పేసుకున్నావు, బాగుంది. అదర్వైజ్ ఏం లేదు, చిన్న చిన్నవి కరెక్షన్స్ చేసుకో, మాడ్యూల్ టెస్ట్కి యూజ్ అవుతుంది నీకు. ఓకేనా? ఓకే మ్యామ్. ఓకే మ్యామ్. ఓకే మ్యామ్. ఓకే మ్యామ్.